वंदे शंभुमुमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे वंदे भक्त जनाश्रयं च वरदं वंदे शिवं शंकरं वंदे भक्त जनाश्रयं च वरदं वंदे शिवं वासुदेव उवाच तत्तः सप्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राप विप्रशि नाम संग्रहमादितः प्राञ्जलिः प्राप विप्रशि नाम संग्रहमादितः उपमन्यु उवाच ब्रह्म प्रोक्तैः ऋषि प्रोक्तैः वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यम् सर्वभूतहितं शुभम् श्रुतै सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैः तत्परमं ब्रह्म प्रोक्तैः सनातनम् वक्षेः यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेनं भवं देवं भक्तस्त्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं न शक्यं विस्तरात् कृत्स्नम् वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतिनामपि वर्षशतैरपि यस्यादिमध्यमान्तानि गम्यं तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् काक्येन माधव किं तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं पक्षे प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यसुज्ञातस्तुतो वै स तदा मया
jagadjoni mahatmanah. Namna kim kisamuddhesyam vakshamavyaktayoninah varadasya varenyasya visvarupasya dhimatah. Namna kim kisamuddhesyam vakshamavyaktayoninah varadasya varenyasya visvarupasya dhimatah. Srununam jayam krishna yaduttam padmayonina dasanama sahasrani yanyaha prapitamaha tani nirmadhya manasa dadbho grutamibho dhrutam giresaram yadha hema pushpasaram yadha madhu dhrutasaram yadha mandaha tadaitasaram adbhutam sarvapapahamidam chaturveda samanvitam prayatnena adhigantavyam dharyam cha prayatatmana mangalyam paushtikam chaiva rakshognam pavanam mahat idam bhaktyaya datamyam sreddhaya nastikaya cha na sreddhadana rupaya nastikaya jitatmane yascha bhyasuyate devam karanatmanamishwaram sakrushna narakam yati sahapurvai sahatmajaihi idam dhyanamidam yogamidam dheyamanuttamam idam japyamidam jnanam rahasyamidamuttamam yam jnatva atyanta kale vigacheta paramam gatim pavitram mangalam medhyam kalyanamidam uttamam idam brahma pura krutva sarva loka pitamahah sarvastavanam rajatve divyanam samakalpayat tada prabhruti chaivaya ishvarasya mahatmanah stavarajayati khyato jagatyamara pujitah brahmalokadayam swarge stavarajovataritah yatastandihi pura prapya tena tandi kruto bhavet svarga chaivatra bhulokam tandina hyavataritah sarva mangala mangalyam sarva papa pranasanam nigadishye maha stavanamuttamam stavam brahmanamapi yad brahma paranamapi yad param tejasamapi yad teja tapasamapi yad tapah syantanamapi yad syanto dyutinamapi yad dyutihi दाम्तानामपि यो दाम्तो धीमतामपि याच धीः देवानामपि यो देवा ऋषीना
भवन्ति यतः पुनः सर्वभूतात्म भूतस्य हरस्यामित तेजसः अष्टोत्तर सहस्रं तु नाम्नां सर्वस्य मे शृणु अष्टोत्तर सहस्रं तु नाम्नां सर्वस्य मे शृणु यत् श्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि यत् श्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि इति श्री शिवसहस्रनामस्तोत्र पीठिका समाप्ता ॐ श्री शिवसहस्रनामस्तोत्रम् ॐ स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चन्नी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतश्चाश्वतो ध्रुवः श्मशानवासी भगवन् खचरो गोचरोदनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयं भूतो आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष केतुर्ग्रहो ग्रहपतिर्वरः चन्द्रसूर्यस्य निः केतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तो नयः कर्ता मृगबाणार्पणो नघः महातप घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महावीर्यो महारेता महाबलः सुवर्णरेता सर्वज्ञा सुबीजो बीजवानः दशबाहुस्त्वनिविशो नीलकण्ठ उमापतिः विश्वरूपस्वयं श्रेष्ठो बलवीरो बलोगणः
वासाः कामयेव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धम्मी बाणहस्तः कपालवान् असने सदग्ने खड्गे तेजस्तेजस्करो निधिः मुष्णेशी च सुभद्रश्च बुधग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्ध्यपि ऊर्ध्वनेता ऊर्ध्वलिङ्गो ऊर्ध्वसायी नभस्थलः त्रिजटी क्षीरवासाश्च रुद्रसेनापतिर्विभुः अहश्चरो नक्तं चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः महानादः सर्वकामश्च दुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो निहो निरालयः सहस्रहस्तो विजयो व्यवसायो यतं द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षया सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्ध्वो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधः वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महासनः विश्वक्षेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालविते विष्णुप्रसादितो यज्ञसमुद्रो बडबामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालविते ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्तगो बली वैणवीपणनीतानि कलिकालकटङ्कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः
vimochanasu sarano hiranyakavachodbhavah mrenajo balachari cha pahichari srutastada sarvaturya ninadi cha sarvatodya parigrahah vyalarupo guhamasi grahamali tarangavit tridasah kaladruktalma sarvabandha vimochanah bandhanasya surendrana yudhishatra vinasanah sankhya prasado durvasa sarvasadhu nishevitah praskandano vibhagajno atulyo yajna bhagavit sarvavaso sarvachari durvasa vasavo marah haimo hemakaro yajna sarvadhari dharottamah lohitaksho mahakshasya vijayaksho visharadah samgraho nigrahah karta sarvachira nivasanah mukhyo mukhyascha dehascha kahani sarvakamadah sarvakala prasadascha subalo balarupadrike sarvakama pradascheva sarvada sarvato mukhah akasha nirvirupascha nipato hyavasah khagah raudrarupam suraditya bahurasmi suvarchasi vasuvego mahavego manovego nisacharah sarvavasi sriyavasi upadeshakaro karah muniratma niralokas sambhagnascha sahasradah pakshicha paksharupascha adidipto vishampatih unmada madanah kamo asvadhyarthakaro yasah vamadevascha vamascha pradakshinascha vamanah siddhayogi maharshischa siddhartha siddhasadhakah bhikshuscha bhikshurupascha vipano mrudurvyayah mahaseno visakhascha sheshtibhavo gavampatih vajrahastascha vishkambhi chamustambhanayevacha vrutta vajaspatyo vajasano nityamasrita pujitah brahmachari lokachari sarvachari vicharavit ishana isvarah kalo nishachari pinakabhrit nimittastho nimittam cha nandin nandikaro harih nandishvarascha nandi cha namdano nandivardhanah bhagahari nihanta cha kalo brahma pitamahah chaturmukho mahalingah चारुलिंगस्तदेवचा लिंगाध्यक्ष सुराध्यक्ष योगाध्यक्ष युगावा
बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः संकल्पश्च गौतमो धनिजागरः दम्भो ह्यदम्भो वैदम्भो वस्यो वसकरः कलिः लोककर्ता पशुपतिः महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवान् चक्रयेव च नीतिर्य नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो धत्व मित्रजिते वेदाकारो मंत्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वसीकरः अग्निज्वालो महाज्वालो यतिधूम्रोहुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः बुत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तपो महाकर्णो महोष्ठश्च महाहनुः महानाशो महाकम्भुर्महाग्रीव श्मशानभाक् महावक्ष महोरस्थो ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठस्य महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वा महामुखः महानभो महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशेषः सामान्य ऋक्सहस्रामिदेक्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तदा अमोघार्धः प्रसादश्च अभिगम्य सुदस्य नः उपकारः प्रियः सर्वः कनकः काञ्चनक्षविः नाभिर्नन्दिकरो भावः पुष्करः स्तपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो
भूतस्तरुर्गणः लोकपालस्तधानोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः गन्धर्वो यदिति स्ताक्षात् सुविज्ञेयः सुशारदः परस्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञकारिः सकामारिः महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेश महादेव विश्वदेवः सुरारिः अहिर्भुज्यो निलाभश्च चेकितानो कविस्तथा अजैकपाच्यकापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः कन्दो वैश्रवणास्तदा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुः यमा सविता रविः उषङ्गुश्च विधाता च मां धाता भूतभावनः विभुर्वन्न विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रोऽनिलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचं चरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्तः सदसत् सर्वरत्नविदे कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादः सिंहदष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जलत्कालः कालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपति अहोरात्रमने
sahita sarva bhutanam nilayascha vibhurbhavah amoghas samyatohyasvo bhojanah pranadharanah dhrutiman matiman dakshah shatrudascha yugadhipah gopali gopatir gramo gocharma vasano harih hiranyabahuscha tatha guhapalah pravesekah prakrushtarir mahaharsho jitakamo jitendriyah gandharascha subhasascha tapasakto radirnarah mahagito mahanrutyo apsarogana sevitah mahaketur mahadhatur naikasanucharascharah avedaniya adeshah sarvagandha sukhavah toranastarano vatah paradhipati khecharah samyogo vardhano vruddho ativruddho gunadhikah nityatma sahayascha devasurapati patihi yuktascha yuktabahuscha devo divisuparvana ashadascha sushadascha druvodharino harah vapura vartamanebhyo vasusreshtho mahapadah shirohari vimarsascha sarvalakshana lakshitah akshascha radayogi cha sarvayogi mahabalah samamnayah tirthadevo maharadhah nirjivo jivano mantrah subhaksho bahukarkasah ratnaprabhuto raktambo mahanavanipanavite moolam vishalohyamruto vyakta vyaktastaponidhih arohanodhirohascha siladhari mahayasah senakalpo mahakalpo yogo yogakaro harih yugarupo maharupo mahanagahano vadhah nyaya nirvapanah padah pandito hyachalopamah bahumalo mahamalah sasi harisulochanah vistaro lavanah kupastriyugas safalodayah trinetrascha vishannambho manividdho jatadharah bindurvisargasumukah sarasarvayudha sahah nivedanasukhajatah sugandharo mahadhanuh gandhapani cha bhagavan uddhana sarvakarmana mandhano bahulo vayuh sakala sarvalochanah talastalah karastali urdhvasamharano maha kshatram suchatro vikhyato loka sarvasrayah kramah mundo virupo vikruto
दंडी कुंडी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्मात्मा शतघ्नि पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेज स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिः अन्तरात्मा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्मी नीलमौळिः पिनाकभृते उमापते उमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः जत्रुहा श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कला काष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजम् लिङ्गमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तम् पिता माता पितामहः स्वर्गद्वारम् प्रजाद्वारम् मोक्षद्वारम् त्रिविष्टपम् निर्वाणम् आह्लादनम् चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजो मरः वीर्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो
sarva devasta pomayaha suyukta sobhano vajri prasana prabhavo vyayaha guhaha kamto nija sargaha pavitram sarva pavanaha srungi srunga priyo babru raja rajo niramayaha abhirama suragana virama sarva sadhanaha lalatakshu visvadevo harino brahma varchasaha tavaranam patischeiva niyamendriya vardhanaha siddhartha siddha bhuta dho chimtya satyam vrata suchihi vratadhipaha param brahma bhaktanugraha karakaha vimukta mukta tejascha srima sri vardhano jagat yiti uttara pithika yadha pradhanam bhagavan iti bhaktya stuto maya yamna brahma dayo deva vidustatvena nashayaha stotam yamachyam vamyam cha tasproshyati jagatpatitam bhaktyatvevam puraskrutya mayo yajnapatir vibhuhu tato bhyanubhnya samprapya stuto mati matam varaha siva me bhihi stuvan devam nama bhihi pushti vardhanai nitya yukta suchir bhutaha praapnotyatmanamatmana yetadi paramam brahma param brahmadhigacchati rushayascheiva devascha stuvanti tena tatparaha stuyamano mahadevaha stutyate niyatatmabhihi bhaktanukampi bhagavanatma samsthakaro vibhu tadaiva cha manushyeshu ye manushyah pradhanatah astika shraddha dhanascha bahubhir janmabhistavaih bhaktyahyananamisanam param devam sanatanam karmana manasa vacha bhavena mita tejasah sayana jagramanascha prajannupavishastada unmisham nimishascheiva chintayantah punaha punaha srunvatasravayam tascha kadayam tascha te bhavam stuvantas tuyamanascha tushyanti charamanti cha janma koti sahasreshu nana samsara yonishu janto vigata papasya bhave bhakti hi prajayate utpanna cha bhave bhakti hi ananya sarva bhavatah bhavinah karanam chasya sarva muktasya sarvada yetad deveshu dushprapam manushyeshu na labhyate nirvighna nirmala rudre bhak
भक्तिरव्यभिचारिणि तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवश्च नो देवः संसारात् तां समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम् मनुष्याणां हृदे देवं नान्याशक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयात् गीयते च स बुद्धेता ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ति एकभक्त्या तु शङ्करे व्रजन्ते तां गतिं तथा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्जमेकं चरेद्भक्तः प्राप्नुयादीक्षितं फलम् एतद्रहस्यं परमम् ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तं विभागमत् महता तपसा प्राप्तं तण्डिना ब्रह्मसद्मने तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अहवैवस्वतो यमः मार्कण्डेयाय वार्षेया नाचिकेतोऽभ्यभाषतः मार्कण्डेयान् मया प्राप्तो नियमेन जनार्दनः तवाप्यहममित्रघ्नस्तवम् दद्याङ्क्य विसृतं स्वर्गमारोग्यमायुष्यं धन्यं वीरेण सम्मितम् न्यासविघ्नं विकुर्वन्ति दानवा यक्ष राक्षसाः पिशाचाया तु धाना वा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्ष्यं तु सोऽस्वमेध फलं लभेत् अभग्नयोगो वर्ष्यं तु सोऽस्वमेध फलं लभेत् सोऽस्वमेध फलं लभेत् Oh,